தசகம் 98 நிஷ்கல பிரம்ம உபாசனம் சாந்திராராகம். யஸ்மின்னேதத் விபாதம் யதைதமபவத் ஏன சேதம் யயேதத் யஸ்மின்னேதத் விபாதம் யதைதமபவத் ஏன சேதம் யயேதத் யோஸ்மாதுத்தீர்ணரூபः கலு சகலமிதம் பாசிதம் யஸ்ய பாசா யோஸ்மாதுத்தீர்ணரூபः கலு சகலமிதம் பாசிதம் யஸ்ய பாசா யோ வாசாம் தூரதூரே புனரபி மனசாம் யஸ்ய தேவா முனீந்திராः யோ வாசாம் தூரதூரே புனரபி மனசாம் யஸ்ய தேவா முனீந்திராः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते। श्री गुरुवायूरप्पा शरणं। यस्मिन्नेतत् विभातं यतैदमभवत् येन चेदं ययेतत् योऽस्मादुत्तीर्णरूपः खलु सकलमिदं भासितं यस्य भासा यो वाचां दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते। श्री गुरुवायूरप्पा शरणं। जन्मातो कर्म नाम स्फुटमिह गुण दोषादिकं वा न यस्मिन् जन्मातो कर्म नाम स्फुटमिह गुण दोषादिकं वा न यस्मिन् लोकानामूतये यः स्वयमनुभजते तानि मायानुसारी लोकानामूतये यः स्वयमनुभजते तानि मायानुसारी बिभ्रच्छक्तिररूपोऽपि च बहुतररूपोऽवभात् अद्भुतात्मा बिभ्रच्छक्तिररूपोऽपि च बहुतररूपो अवपात् अद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। श्री गुरुवायूरप्पा शरणं। जन्मातो कर्म नाम स्फुटमिह गुणदोषादिकं वा न यस्मिन् लोकानामूतये यः स्वयमनुभजते तानि मायानुसारी बिभ्रच्छक्तिररूपोऽपि च बहुतररूपोऽवभात् अद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। श्री गुरुवायूरप्पा शरणं। नो तिर्यञ्चं न मर्त्यं न च सुरम् असुरं न स्त्रियं नो पुमांसं नो तिर्यञ्चं न मर्त्यं न च सुरम् असुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्म जातिं गुणमपि सतसद्वापि ते रूपमाहुः न द्रव्यं कर्म जातिं गुणमपि सदसद्वापि ते रूपमाहुः। शिष्टं यत्स्यान्निषेधे सति निगमसतैः लक्षणावृत्तितस्तत् शिष्टं यत्स्यान्निषेधे सति निगमशतैः लक्षणावृत्तितस्तत् कृच्छ्रेण वेद्यमानं परमसुखमयं भाति तस्मै नमस्ते कृच्छ्रेण वेद्यमानं परमसुखमयं भाति तस्मै नमस्ते। श्री गुरुवायूरप्पा शरणं। नो तिर्यञ्चं न मर्त्यं न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्म जातिं गुणमपि सदसद्वापि ते रूपमाहुः। शिष्टं यत्स्यान्निषेधे सति निगमशतैः लक्षणावृत्तितस्तत् कृच्छ्रेण वेद्यमानं परमसुखमयं भाति तस्मै नमस्ते। श्री गुरुवायूरप्पा शरणं। मायायां बिम्बितस्त्वं सृजसि महदहङ्कारतन्मात्रभेदैः मायायां बिम्बितस्त्वं सृजसि महदहङ्कारतन्मात्रभेदैः। भूतग्रामेन्द्रियाद्यैः अपि सकलजगत्स्वप्नसङ्कल्पकल्पं भूतग्रामेन्द्रियाद्यैः अपि सकलजगत्स्वप्नसङ्कल्पकल्पं भूयः संहृत्य सर्वं कमटैव पदान् आत्मना कालशक्त्या भूयः संहृत्य सर्वं कमटैव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। श्री गुरुवायूरप्पा शरणं। मायायां बिम्बितस्त्वं सृजसि महदहङ्कार तन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैः अपि सकलजगत्स्वप्नसङ्कल्पकल्पं भूयः संहृत्य सर्वं कमटैव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। श्री गुरुवायूरप्पा शरणं। शब्दब्रह्मेति कर्मेत्यणुरिति भगवन् काल इत्यालपन्ति शब्दब्रह्मेति कर्मेत्यणुरिति भगवन् काल इत्यालपन्ति त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानं त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानं वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभिधं तत्तु तत्त्वं वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभिधं तत्तु तत्त्वं प्रेक्षामात्रेण मूल प्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते। प्रेक्षामात्रेण मूल प्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते। श्री गुरुवायूरप्पा शरणं। शब्दब्रह्मेति कर्मेत्यणुरिति भगवन् काल इत्यालपन्ति त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानं वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभिधं तत्तु तत्त्वं प्रेक्षामात्रेण मूलप्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते। श्री गुरुवायूरप्पा शरणं। सत्त्वेनासत्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा सत्त्वेनासत्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा दत्ते या सावविद्या गुणपणिमतिवत् विश्वदृश्यावभासं दत्ते या सावविद्या गुणपणिमतिवत् विश्वदृश्यावभासं विद्यात्वं सैव याता श्रुतिवचनलवैः यत्कृपास्यन्दलाभे विद्यात्वं सैव याता श्रुतिवचनलवैः यत्कृपास्यन्दलाभे संसारारण्यसद्यः त्रुटन परसुतां एति तस्मै नमस्ते। संसारारण्यसद्यः त्रुटन परसुतां एति तस्मै नमस्ते। श्री गुरुवायूरप्पा शरणं। सत्त्वेनासत्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा दत्ते या सावविद्या गुणपणिमतिवत् विश्वदृश्यावभासं विद्यात्वं सैव याता श्रुतिवचनलवैः यत्कृपास्यन्दलाभे संसारारण्यसद्यः त्रुटनपरसुतां एति तस्मै नमस्ते। श्री गुरुवायूरप्पा शरणं। भूषासु स्वर्णवध्वा जगति घटसरावादिके मृत्तिकावत् भूषासु स्वर्णवध्वा जगति घटसरावादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदुनापि अद्वितीयं वपुस्ते तत्त्वे सञ्चिन्त्यमाने स्फुरति दधुनापि अद्वितीयं वपुस्ते। स्वप्नद्रष्टुप्रबोधे तिमिरलयविधौ जीर्णरज्जोऽस्य यद्वत् स्वप्नद्रष्टुप्रबोधे तिमिरलयविधौ जीर्णरज्जोश्च यद्वत्। विद्यालाभे तथैव स्फुटमपि विकसेत्। कृष्ण तस्मै नमस्ते। विद्यालाभे तथैव स्फुटमपि विकसेत्। कृष्ण तस्मै नमस्ते। श्रीगुरुवायूरप्पा शरणं। भूषासु स्वर्णवद्वा जगति घटशरावादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति दधुनापि अद्वितीयं वपुस्ते। स्वप्नद्रष्टुप्रबोधे तिमिरलयविधौ जीर्णरज्जोश्च यद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत्। कृष्ण तस्मै नमस्ते। श्रीगुरुवायूरप्पा शरणं। यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तदान्ये। यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तदान्ये। यद्भीताः पद्मजात्याः पुनरुचितबलीन् आहरन्तेऽनुकालं। यद्भीताः पद्मजात्याः पुनरुचितबलीन् आहरन्तेऽनुकालं। येनैवारोपिताः प्राङ् निजपदमपि ते चाविदारश्च पश्चात्। येनैवारोपिताः प्राङ् निजपदमपि ते चाविदारश्च पश्चात्। तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामं। तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामं। श्रीगुरुवायूरप्पा शरणं। यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तदान्ये। यद्भीताः पद्मजात्याः पुनरुचितबलीन् आहरन्तेऽनुकालं। येनैवारोपिताः प्राङ् निजपदमपि ते चाविदारश्च पश्चात्। तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामं। श्रीगुरुवायूरप्पा शरणं। त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं। त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं। त्रीशानामैक्यरूपं त्रिभिरपि निगमैर्गीयमानस्वरूपं। त्रीशानामैक्यरूपं त्रिभिरपि निगमैर्गीयमानस्वरूपं। तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं। तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं। त्रैकाल्ये भेदहीनं त्रिभिरहमनिशं योगभेदैः भजे त्वां। त्रैकाल्ये भेदहीनं त्रिभिरहमनिशं योगभेदैः भजे त्वां। त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्यक्षरस्यैकवाच्यं। त्रीशानामैक्यरूपं त्रिभिरपि निगमैर्गीयमानस्वरूपं। तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं। त्रैकाल्ये भेदहीनं त्रिभिरहमनिशं योगभेदैर्भजे त्वां। श्रीगुरुवायूरप्पा शरणं। सत्यं शुद्धं विबुद्धं जयति तव वपुर्नित्यमुक्तं निरीहं। सत्यं शुद्धं विबुद्धं जयति तव वपुर्नित्यमुक्तं निरीहं। निर्द्वन्द्वं निर्विकारं निखिलगुणगणव्यञ्जनाधारभूतं। निर्द्वन्द्वं निर्विकारं निखिलगुणगणव्यञ्जनाधारभूतं। निर्मूलं निर्मलं तन् निरवधि महिमोल्लासि निर्लीनमन्तक। निर्मूलं निर्मलं तन् निरवधि महिमोल्लासि निर्लीनमन्तक। निस्सङ्गानां मुनीनां निरुपमपरमानन्द सान्द्रप्रकाशं। निस्सङ्गानां मुनीनां निरुपमपरमानन्द सान्द्रप्रकाशं। श्रीगुरुवायूरप्पा शरणं। सत्यं शुद्धं विबुद्धं जयति तव वपुर्नित्यमुक्तं निरीहं। निर्द्वन्द्वं निर्विकारं निखिलगुणगणव्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधिमहिमोल्लासि निर्लीनमन्तः निस्सङ्गानां मुनीनां निरुपमपरमानन्द सान्द्रप्रकाशं श्रीगुरुवायूरप्पा शरणं। दुर्वारं द्वादशारं त्रिशतपरिमिलत्षष्टिपर्वाभिवीतं दुर्वारं द्वादशारं त्रिशतपरिमिलत्षष्टिपर्वाभिवीतं सम्भ्राम्यत्क्रूरवेगं क्षणमनुजगदाच्चित्य सन्धावमानं सम्भ्राम्यत्क्रूरवेगं क्षणमनुजगदाच्चित्य सन्धावमानं चक्रं ते कालरूपं व्यतयतु न तु मां त्वत्पथैकावलम्बं चक्रं ते कालरूपं व्यतयतु न तु मां त्वत्पदैकावलम्बं विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौगात् विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौगात्। श्रीगुरुवायूरप्पा शरणं। दुर्वारं द्वादशारं त्रिशतपरिमिलत्षष्टिपर्वाभिवीतं सम्भ्राम्यत्क्रूरवेगं क्षणमनुजगदाच्चित्य सन्धावमानं चक्रं ते कालरूपं व्यतयतु न तु मां त्वत्पदैकावलम्बं विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौगात्। श्रीगुरुवायूरप्पा शरणं। श्रीहरये नमः।